ओम शिवशक्ति समारंभां भास्कराचार्य मध्यमाम् अस्मत् श्रीनाथ पर्यन्तां वन्दे गुरु परंपराम्. Om. So I forgot, like, what number were we supposed to review from on chapter 5? Rishiruvaja. 101 to the end, I think. Okay, Uma, will you be able to do it? Sure. Yeah, 101 to the end. Okay. Shall I start? Yeah. Okay. Rishiruvacha Nisham yeti vacha shumbhas satada chandamundayoh preshayamasa sugrivam dutam devya mahasuram iti cheti cha bhaktavya sagatva vachanan mama yatha chabhyeti sampritya tatha karyam tvaya laghu satatra gatva yatraste shailoddeshe tishobhane सा देवी तां ततः प्राहर्क्ष्लक्ष्णं मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भैस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारिः शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोदमथनोद्भूतम् अश्वरत्नं ममामरैः उच्चैश्रवसंज्ञं तत्प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वम् अस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुर्विक्रमं भजत्वं चञ्चलापाङ्गिरत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् देव्य उवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत्परिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मैवं त्वं देवी ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुभ्रनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवि किं पुनः स्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखं सा त्वं गच्छ मय्यैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामागमिष्यसि देव्य उवाच एवमेतद्बली शुम्भो निशुम्भाश्चातिवीर्यवान् एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः
तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत्. And you want to do the first, I think now if we stopped at 9, right? On the 6th. Sure. Om Klim Rishiruvacha इत्याकर्ण्यवचो देव्या सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट् ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशुत्वं स्वसैन्यपरिवारितः तमानय बलात् दुष्टां केशाकर्षण विह्वलां तत्परित्राणदः कश्चिद्ध्यदिवोत्तिष्ठते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा. ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतषष्ट्या सहस्राणाम् धृतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचल संस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयां येष केशाकर्षण विह्वलाम्. Yeah. And the first line of 6th one is just Om Rishiruvacha, not Om Klim Rishiruvacha. Does your book have Klim there? Yeah. I mean, you don't have to say that because the beginning of the 5th chapter to the end is Klim is the mantra, but you don't have to put the root word there. I just checked in the latest printout; it was not there either. Okay, this is the 6th chapter. Yeah, the 6th chapter. Only the 5th chapter beginning Klim comes. Oh, before every they put Klim. That's what. That is only for the homam. You say that. So when we did the homam, you say that bija mantra every time. So the first chapter is Hreem. It begins with Om Hreem Rishiruvacha. Okay. And then it ends with Hreem Om. So that Hreem gets completed. Okay. Then I'm sorry. And then the Klim starts in the beginning of the 5th chapter and it ends at the end of the 13th chapter. So you don't have to put that. Yeah. Okay, anyway, you don't have to put it. Yeah. Okay. We'll start with 10. So Ammu Chechi and Gopiji, you can be students today. Okay. First start. So Devyu Vacha Daityeshvarena Prahito Balavan Bala Sambritaha Balanna Yasi Mamevam Tataha. So put that ich sound. Tatah Kim Te Karomyaham. Devyuvacha Daiteshvarena Prahito Balavan Bala Samvritaha Balanayasi Mamevam Tatah Kim Te Karomyaham. Amuchichi, go ahead. Devyuvacha Daiteshvarena Prahito Balavan Bala Samvritaha Balannayasi Mamevam Tadah Kim Te Karomyaham. Devyuvacha Daityeshvarena Prahido Balavan Balasamvridaha Balannayasi Mamevam Tadah Kim Te Karomyaham. Devyovacha Daiteshvarena Prahito Balavan Balasamvritaha Balannayasi Mamevam Tatah Kim Te Karomyaham. Devyovacha Daiteshvarena Prahito Balavan Balasamvritaha Balannayasi Mamevam Tatat Kim Te Karomyaham. Rishiruvacha Ityuktaha. So put the is there. Ityuktas Sobhya Davatam Asuro. You can break that ma into Davatam Asuro if you want. Dhumra Lochanaha Hum Kare Naiva. So that hum you can emphasize. So hum Kare Naiva Tam Bhasma Sa Chaka Rambika Tataha. So when this Dhumra Lochana is one of the like a general of Chanda and Munda. So Chanda, they send Dhumra Lochana first
to fight with Devi. So she just says hum. That's the sound she makes. And when she makes that sound, he becomes bhasma. He just gets burnt into ashes. So humkarena tam bhasma. That's the meaning there. So that hum you can just emphasize a little bit, that because it's a sound that is coming there. So Rishiruvacha ityuktasobhyadhavattam asuro dhumralochanah humkarenaiva tam bhasma sachakarambika tatah. ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्ताम् असुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका ततः ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्ताम् असुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका ततः ऋषिरुवाच इत्युक्तः तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका ततः Chakarambika. That's the चकाराम्बिका ततः ऋषिरुवाच इत्युक्तः ताम् असुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका ततः. Gopiji, that first line, that dhavat tam, there's a it, there are two its coming, the it and then a ta coming. So sobhya dhavat tam. Okay. So that first it I didn't hear here. Okay. So sobhya dhavat tam. Correct. Yeah. Okay. Atha kruddam mahasainyam asuranam. You can break it at that ma if you want. So mahasainyam asuranam tathambika bavarsha sayakais tikšnais thatha shakti parashvadhaihi. Ata kruddham mahasainyam asuranam tathambika bavarsha sayakais tikšnais thatha shakti parashvadhaihi. अथ क्रुद्धं महासैन्यमसुराणां तदाम्बिका ववर्षसायगैस्तीक्ष्णैस्तदा शक्तिपरश्वधैः. Yeah, the second line is tikšnais, right? So the K letter sound has to come. Tikšnais. तीक्ष्णै. अथ क्रुद्धं महासैन्यमसुराणां तदाम्बिका ववर्षसायगैस्तीक्ष्णैस्तदा शक्तिपरश्वधैः. अत क्रुद्धं महासैन्यम् असुराणां तथाम्बिका ववर्ष सायकैस्तीक्ष्णैस्तथा शक्ति परश्वथैः. अथ क्रुद्धं महासैन्यम् असुराणां तथाम्बिका ववर्ष सायकैस्तीक्ष्णैस्तथा शक्ति परश्वथैः. Tato duta sataha is there. So put that ich sound, her sound to join. Tato duta satah kopat kritva nadam subhairavam papatasura senayam simho devyaha. So put a is there. Devyas swavahanaha. Tato duta satah kopat kritva nadam subhairavam papatasura senayam simho devya swavahanah. तदो दुदसडः कोपात् कृत्वा नादं सुभैरवं पपादासुरसेनायां सिंहो देव्या स्ववाहनः. तदो दुदसडः कोपात् कृत्वा नादं सुभैरवं पपादासुरसेनायां सिंहो देव्या स्ववाहनः. ततो थुत सटः कोपात् कृत्वा नादं सुभैरवं पपातासुर सेनायां सिंहो देव्या स्ववाहनः. ततो थुत सटः कोपात् कृत्वा नादं सुभैरवं पपातासुर सेनायां सिंहो देव्या स्ववाहनः. कांश्चित् कर प्रहारेण
दैत्यानास्येन चापरान् आक्रम्य चादरेणान्यान् स जगान महासुरान् कांश्चित् करप्रहारेण दैत्यानासेन चापरान् आक्रम्य चाधरेणान्यान् स जघान महासुरान् कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जघान महासुरान् कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चादरेणान्यान् स जघान महासुरान् कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जघान महासुरान् कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जघान महासुरान् केषांचित् पाटयामास nakaihi is there, so put that ih sound again. Nakaih koshtani kesari tatha thala praharena shiramsi short c shiramsi kritavan pritak केषांश्चित् पाटयामास नखैः कोष्ठानि केसरीं तथा तलप्रहारेण शिरांसि कृतवान् पृथक् केषाञ्चित् पाडयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् केषाञ्चित् पाडयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् which chinna, so first a half ch is coming, then a ch is coming, so which chinna bahu shirasaha, so put that ich again, shirasah kritastena tathapare papau cha rudiram koshtad anyesham, or you can say it together, koshtad anyesham dhuta kesaraha विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपौ च रुदिरं कोष्ठादन्येषां धुतकेसरः विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां धुतकेसरः विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां धुतकेसरः विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोशात् अन्येषां धुतकेसरः The second line is koshtha, okay, the tha, yeah. कोष्ठात् Yeah. विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठात् अन्येषां धुतकेसरः क्षणेन तत् बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहने नाति कोपिना क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहने नाति कोपिना क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना
क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिता कोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी लॉन्गी देवी केसरिना ततः श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिना ततः श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षयिदं कृष्णं देवी केसरिणा ततः श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षयिदं कृष्णं देवी केसरिणा ततः श्रुत्वा तम् असुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिना ततः श्रुत्वा तम् असुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिना ततः चुकोप दैत्यादि patihi is there, so you can put a ish there to join. So daityadi patish shumbaha, again put a if to join. Shumba praspuri thadaraha agnya payamasa chathau chanda mundau mahasurau. चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरितादरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास चौतौ चण्डमुण्डौ महासुरौ चतौ आज्ञापयामास चतौ चतौ अर्थौ तौ तौ ओके चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर् बहुभिः, so put a if बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु. हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु. हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु. हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु. हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु. हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु. केशेष्वाकृष्य, so you can try to say that together. केशेष्वाकृष्य बद्वा वा यदि वहा, so put a is there, यदि वस संशयो युधि तदा शेषायुधै, say it together, तदा शेषायुधैहि, so put a is शेषायुधैस्. Next word you can break it into if you want to. Sarvair asurair vinihanyatam. Sarvair asurair vinihanyatam. केशेष्वाकृष्य भद्वा वा यदि वः संशयो युधि
तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैः असुरैर्विनिहन्यताम् सर्वैरसुरैर्विनिहन्यताम् केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् लास्ट वन तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रम् आगम्यतां बद्ध्वा गृहीत्वा थामथाम्बिकाम् ओम तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ओम तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ॐ तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ॐ तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रम् आगम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ॐ तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रम् आगम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ॐ So let me just record the 6th chapter, the full one. Rajesh, are you recording from 1 or from 10? Yeah, I'll record from 1. Oh, thank you. Om Rishiruvacha Ityakarnyavacho Devya Saduto Marshapuritah Samachashta Samagamya Daitya Rajaya Vistarat Tasya Dutasya Tadvakyam Akarnyasurarattatah Sakrodah Praha Daityanam Adibham Dhumralochanam He Dhumralochana Swasainya Parivaritah कामानय बलाद् दुष्टां केशाकर्षण बिह्वलां तत्परित्राणदः कश्चिद् यदि वोत्तिष्ठते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतः षष्ट्या सहस्राणाम् असुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचल संस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भ निशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान् याम्येष केशाकर्षण बिह्वलां देव्योवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्ताम् असुरो धूम्रलोचनः हुंकारेणैव तं भस्मसाचकाराम्बिका ततः अत क्रुद्धं महासैन्यमसुराणां तताम्बिका बवर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततो दुतसठः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् सजगान महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी
तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपौ च रुदिरं कोष्ठादन्येषां धुतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षयितं कृत्स्नं देवी केसरिना ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरितादरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ओम okay, all right, so that completes 6. So we'll get started with 7. So maybe Uma and Priya, you can be students for the next half. Okay. Sure. So, Om Rishiruvacha Agnyaptaste Tato Daityash Chanda Munda Purogamaha Chaturanga Balopeta Yayurab Yudhyata Yudhaha. Om Rishiruvacha Agnyaptaste tato daityash Chandamunda Purogamaha Chaturanga Balopeta Yayurabhyudyata Yudhaha. Om Rishiruvacha Agnaptaste tato daityashchandamunda purogamaha Chaturanga balopeta yayurabhyudhyata yudhaha. Om Rishiruvacha Agnaptaste tato daityashchandamunda purogamaha Chaturanga balopeta yayurabhyudhyata yudhaha. Om Rishiruvacha Ajñaptaste tato दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः Om Rishiruvacha Ajñaptaste tato दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः Dadrushuste Tato Devim Ishat Dhasam. So you can break it at that me or ma there. So Devim Ishat Dhasam Vyavastitham Simhasyopari Shailendra Shringe Mahati Kanchane. Dadrushuste Tato Devim Ishat Dhasam Vyavastitham Simhasyopari Shailendra Shringe Mahati Kanchane. Dadrishuste tato devi mishadvasam vyavasthitam simhasyopari shailendra shringhe mahati kanchane. Dadrishuste tato devi mishadvasam vyavasthitam simhasyopari shailendra shringhe mahati kanchane. Tuma, the first line, Devim Isha Dhasam. I'm hearing dwa. I'm hearing a v sound coming there. Just dasam. Okay. Should I say it one more time? No, that's okay. You just got it, right? Isha Dhasam. Dadrishuste tato devim ishaddhasam vyavasthitam simhasyopari shailendra shringe mahati kanchane. Dadrishuste tato devim ishaddhasam vyavasthitam simhasyopari shailendra shringe mahati kanchane. Te drishtva tam samadhatum udyamam chakrurudhyataha. You can say that word together. Chakrurudhyataha. Akrishta chapa siddharas. So that you have to see it together. Akrishta chapa siddharas tathanye tat samipagaha. Te drishtva tam samadhatum udyamam chakrurudhyataha.
आकृष्टचापासिधरास्तथान्येतत्समीपगाः ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुध्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः. In that first line at the end, last word, if you want to say it, if you want to break it, you can even say chakrur udhyataha. It is. If what you can say chakrur udhyata together too. That's fine. Okay. ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुध्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः. ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यताः आकृष्टचापसिधरास्तथान्ये तत्समीपगाः. Chapa, akrishta chapa. You have a extra a there, right? चापासिधरास्. Yeah. Right. That's what you have, right? Correct. Yeah. ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः. Correct. Yeah, correct. Tataha, so put the ich sound. Tatah kopam chakarochair ambika. You can break at that r, you can break it into ir and a. So chakarochair ambika tanarin prati kopena chasya vadanam mashi varnama bhoot tada. Double th is coming there, bhoot tada. Tatah kopam chakarochairambika tanarim prati kopena chasya vadanam mashi varnama bhuttadha. ततः कोपं चकारोच्चैरम्बिका तानरीं प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तदा. ततः कोपं चकारोच्चैरम्बिका तानरीं प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तदा. ततः कोपं चकारोच्चैरम्बिका तानरीं प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तदा. ततः कोपं चकारोच्चैरम्बिका तानरीं प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तदा. Brukuti kutilat tasya lalata phala kad drutam kali karala vadana vinishkrantasi phashini. So the way this thing goes, right, is there is this Chandika Mahalakshmi, who is the union of Durga, Lakshmi and Saraswati, on which the whole Durga Saptasati combined is based. So here that Chandika Mahalakshmi is sitting on the lion, which is what it says in third one, Simhasyopari Shailendra Shringhe Mahati Kanchane. So Chanda and Munda are coming now, and then she's sitting on the lion in the Himalayas. And then when Chanda and Munda come, then from the middle of her like Brukuti, so from the middle of her eyebrows comes Kali. So Kali is coming out. So that's why it says Kali Karala Vadana Vinishkranta Sipashini. So Kali is coming out now, and she's the one who's, and then they describe the how Kali is looking, right, in the next couple of stanzas. And then the Kali is the one who then goes and fights Chanda and Munda. And when because she kills Chanda and Munda, that's why she's called Chamunda. So in some places it's called Chamunda Devi, because that's a version of Kali who kills Chanda and Munda. Right. So anyway, so Brukuti Kutilat, so I think I said it already, sorry. Brukuti Kutilat Tasya Lalata Phalaka Drutam Kali Karala Vadana Vinishkrantasi Pashini. भ्रुकुटी कुटिलात्तस्या ललाटफलकाद्धृतं कालीकरालवदना विनिष्क्रान्तासि पाशिनी. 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 Vichitra Khadvangadara Naramala Vibhushana
द्वीपि चर्म परिधाना शुष्क मांसाथि भैरवा विचित्र खड्वांगधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्क मांसाति भैरवा विचित्र खट्वांगधरा नरमाला विभूषणा द्वीपि द्वीप द्वीप sorry द्वीपि चर्म द्वीपि चर्म okay द्वीपि चर्म परिधाना शुष्क मांसाति भैरवा विचित्र खट्वांगधरा नरमाला विभूषणा Naramala. So Naramala, she's wearing a garland of skulls. So Okay. Naramala Vibhushana. विचित्र खट्वांगधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्क मांसाति भैरवा विचित्र खड्वांगधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्क मांसादि भैरवा विचित्र खड्वांगधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्क मांसादि भैरवा Ati Vistara Vadana Jihwa. Jih, the her comes first. Half ha. Jihwa, which means tongue. Jihwa Lalana Bhishana Nimagna Rakta Nayana Nadha Purita Dingmukha. Ati Vistara Vadana Jihwa Lalana Bhishana Nimagna Rakta Nayana Nada Purita Dingmukha. अति विस्तार वदना जिह्वा ललन भीषणा Jihwa. The ha comes first. Yeah. अति विस्तार वदना जिह्वा ललन भीषणा निमग्ना रक्त नयना नादा पूरित दिङ्मुखा अति विस्तार वदना जिह्वा ललन भीषणा निमग्ना रक्त नयना नादा पूरित दिङ्मुखा अति विस्तार वदना जिह्वा ललन भीषणा निमग्ना रक्त नयना नादा पूरित दिक्मुखा अति विस्तार वदना जिह्वा ललन भीषणा निमग्ना रक्त नयना नादा पूरित दिक्मुखा. So it's not dikmukha, it's dingmukha. Ng sound is coming there. Dingmukha. Yeah. Sa veghe nabhi patita ghatayanti mahasuran sainye tatra surarinam abhakshayata. So that ma you can break into im and a. Surarinam abhakshayata tad balam. Savegena bipatita ghatayanti mahasuran sainye tatra surarinam abhakshayata tadbhalam. सावेगेना भिपतिता घातयन्ति महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम् सावेगेना भिपतिता घातयन्ति महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम् सावेगेनाभिपतिता घातयन्ति महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम् सावेगेनाभिपतिता घातयन्ति महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम्. Parshni graha, again that ing sound is parshni grahang kushak grahi short hi grahi yodha ghanta samanvithan samadayeka hastena mukhe chikshepa baranan. Parshnigrahan kushagrahi yoda ghanta samanvitan samadayeka hastena mukhe chikshepa varanan. पार्ष्णिग्राह कुशंगा Graha ing. Oh, graha, okay. The grahang and the graha kapran there's an ing. And Okay, in sound is coming. पार्ष्णिग्राहं कुशग्रा योध घंटा समन्वितान् समादायैक हस्तेन मुखे चिक्षेप वारणान् पार्ष्णिग्राहं
पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् पार्ष्णिग्राहाङ्कुशग्राहि योधखण्डा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् पार्ष्णिग्राहाङ्कुशग्राहि योधखण्डा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योदं तुरगै रथं सारथिना सह निक्षिप्य वक्त्रे दशनैश् चर्वयन्त्यति भैरवम् तथैव योद्धं तुरगै रथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यति भैरवम् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्रे दशनैश्चर्वयन्त्यति भैरवम् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्रे दशनैश्वर्ययन्त्यति भैरवम्. So first nikshipya vaktre tra so vaktre Oh, okay. vaktre Okay. dashanaish charvayantyati. Just try that line again, whole line. Okay. तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यति भैरवम्. Charva. Okay, sorry. निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यति भैरवम्. Correct. तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यति भैरवम् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यति भैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्य मुरसान्यम अपोतयत. We can say it together too. मुरसान्यम अपोतयत. एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्य मुरसान्यम अपोतयत. एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत्. एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत्. एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमपि अपोथयत्. एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत्. तैर्मुक्तानि च शस्त्राणि, all small knees, महास्त्राणि तथासुरैः मुखेन जग्राह रुषा दशनैर्मथितान्यपि. तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह रुषा दशनैर्मथितान्यपि. तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि. तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि. तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह रुषा दशनैर्मथितान्यपि. तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह रुषा दशनैर्मथितान्यपि. Two more and we'll stop today. Balinam tat balam sarvam asuranam. You can break that ma. Sarvam asuranam duratmanam mamardha bakshayach. So this is a little, this line is a tough line. So mamardha bakshayach chanya
nanyam chatada yat tatha. That's what you can break. So mamardha bhakshayach chanya nanyam chatada yat tatha. Balinam tad balam sarvam asuranam duratmanam mamardha bhakshayachanya nanyam chathadayat tatha. Balinam tadbalam sarvam asuraणां duratmanam mamarda bhakshayachanyan nanyan chatadayat tatha. Balinam tadbalam sarvam asuraणां duratmanam mamarda chanyan. I'm struggling with this I one. think just break it at the chanya. So mamardha bhakshayach chanya nanyam chatadayat tatha. Okay. Mamarda bhakshayachanya nanyam chatadayat tatha. Yeah. Okay, that's Yeah. Should I say Balinam one? tad No, that's okay. It's good. Balinam tad balam sarvam asuranam duratmanam mamardha bhakshayachanya nanyam chatadayat tatha. Balinam tad balam sarvam asuranam duratmanam mamardha bhakshayachanya nanyam chatadayat tatha. Asina nihataha. So put that ich sound there. Nihatah kechit khadvanga taditaha. Khadvanga taditaha. Jagmur vinasham asura or vinasham asura together. Dantagra bihathas tatha. Asina nihatah kechit khadvanga taditaha. Jagmur vinasham asura dantagra bihathas tatha. Asina nihatah kechit khatvangataditaah jagmur vinasham asura dantagra bihatas-tatha. Asina nihatah kechit khatvangataditaah jagmur vinasham asura dantagra bihatas-tatha. Asina nihatah kechit khadvangataditaah jagmur vinasham asura dantagra bihatas-tatha. Asina nihatah kechit khadvangataditaah jagmur vinasham asura dantagra bihatas-tatha. Stop here. I'll just do a recording of 1 to 15. Rajesh, can you one time repeat 11, the second line of 11, please? तथैव योद्धं तुरगै रतं सारथिना सह निक्षिप्य वक्त्रे दशनैः चर्वयन्त्यति भैरवम्. Thank you. Okay. ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीम् ईषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासिदरास्तथान्येतत्समीपगाः ततः कोपं चकारोचैरम्बिका तानरीं प्रति कोपेन चास्या वदनं मषीवर्णमभूत्तथा भ्रुकुटीकुटिलात्तस्या ललाटफलकाद्रुतं कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रखड्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परिधाना शुष्क मांसाति भैरवा अतिविस्तार वदना जिह्वा ललन भीषणा निमग्ना रक्त नयना नादा पूरित दिङ्मुखा सावेगेना विपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम्
पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् समादाह्यैकहस्तेन मुखे चिक्षेपवारणान् तथैव योद्धं तुरगैरतं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यति भैरवम् एकं जग्राह केशेषु ग्रीवायामत चापरं पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह रुषा दशनैर्मतितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्धा भक्षयच्चान्यानन्यांश्चाताडयत्तथा असिना निहताः केचित् खड्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा. Okay, so we'll end the class here today.